श्री श्रीनिवास गोविन्द श्रीवेङ्कटेशा गोविन्द भक्तवत्सलगोविन्द भागवत प्रिय गोविन्द नित्यनिर्मला गोविन्द निलमेध श्यामा गोविन्द पुराणपुरुष गोविन्द पुण्डरी काक्षा गोविन्द गोविन्द हरिगोविन्द गोकुलनन्दन गोविन्द गोविन्द हरिगोविन्द गोकुलनन्दन गोविन्द नन्दनन्दन गोविन्द नवनित चोरा गोविन्द पशुपालक श्री गोविन्द पापविमोचन गोविन्द दुष्टसंहार गोविन्द दुरित निवारण गोविन्द शिष्ट नमो जन्मस्यानिर्भवति भारत अक्लुत्ता धर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे संभवामि ಪರಮಾತ್ಮ ಕೊಡ್ತಾ ಇದ್ದಾನೆ ಯಾವಾಗ ಜಗತ್ತಿನಲ್ಲಿ ಅಧರ್ಮ ಹೆಚ್ಚಾಗತ್ತೆ ಆಗ ಧರ್ಮ ಸಂಸ್ಥಾಪನೆಗೋಸ್ಕರ ನಾನು ಮತ್ತೆ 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 ಬರ್ತೀನಿ ಅಂತ ಹೇಳ್ತಾ ಮತ್ತೆ ಬರ್ತಾ ಇದ್ದೇನೆ ಯಾಕೆಂದ್ರೆ ಆ ಭಗವಂತನ ಸೃಷ್ಟಿಯೇ ಹಾಗೆ ಆ ಸಮತೋಲನವನ್ನ ಅದನ್ನ ತಾನು ನಿರ್ದಿಷ್ಟವಾಗಿ ಇಟ್ಕೋಬೇಕು ಅಂತೇಳಿ ಭಗವಂತ ತಾನೇ ಧರೆಗೆ ಬಂದು ಯಾವಾಗಲೂ ಧರ್ಮ ಸಂರಕ್ಷಣೆಯ ಕಾರ್ಯ ಅವನು ಮಾಡ್ತಾನೆ ಹೋಗ್ತಾನೆ श्रीनिवासः गोविन्द श्री वेङ्कटेशः गोविन्दः गोविन्द हरिगोविन्द गोकुलनन्दन गोविन्द गोविन्द हरिगोविन्द गोकुलनन्दन गोविन्द गोविन्द हरिगोविन्द गोकुलनन्द